मदवदन्नः भगप्रणोजनयगोभिरश्वैः भगप्रद्रभन्द्रवन्तः स्याम उतेदानीम् भगवन्तः स्याम उत प्रवृत्त उत मध्ये अन्ना उतोदितामघवन् सूर्यस्य वयम् देवानागोगमतौ स्याम भग एव भगभागो अस्तु देवाः तेन वयम् भगवन्तः स्याम तन्त्वा भग सर्वयुज्यो हवीमि स न भगपुर एता भवेह समध्वरा ज्योतसो नमन्त दधिग्रामे वसुचये पदाय अर्वाचीनम् वसुविदम् भगन्नः रथमिवाश्वावादिन आवहन्तु अश्वावतीर्गोमतीर्नवशासः वीरवतीः सदमच्छन्तु भद्राः गुरुन्दुहाना विश्वरः प्रवीणाः यूयम् पात स्वस्तिभिः सदा नः सदानम् भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओ